देलियै ने। हँ, ई सबके जहिना बढ़ेला चंदा सबके बढ़ाबऽ हुनका सबके। एतानि गंध पुष्प धूप वस्त्र यथाभाग नैवेद्यानि भोग्य ऋषि सहित श्रीमद उग्रतारा नील सरस्वती एक जटा देवी नमो तत्सत् नमो तत्सत् नमो अद्य मुखे मासे शुक्ले पक्षे तृतीयायां तिथौ गोत्र नाम मने नाम सब गोटे जानि लिअ। गोत्रस्य सब गोटे नाम लए लेबै अपन अपन। सांग सायुध सवाहन सपरिवार अक्षोभ्य ऋषि सहित श्रीमद उग्रतारा नील सरस्वती एक जटा देवी प्रसन्नार्थे तुभ्यमेव समर्पयामि। अच्छा बोला प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चंद्रघंटेति कूष्मांडेति चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकृतिता एष धूपः सांग सायुध सवाहन सपरिवार अक्षोभ्य ऋषि सहित श्रीमद उग्रतारा नील सरस्वती एक जटा देवी अर्पणमस्तु। एक जगह ओहि पर सब गोटे देल एहिठाम। ओम तत्सत् ओम तत्सत् ओम अद्यः मुखे मासे शुक्ले पक्षे तृतीयायां तिथौ सिद्धियोगे सांग सायुध सवाहन सपरिवार एतानि द्रव्य दान अक्षोभ्य ऋषि सहित श्रीमद उग्रतारा नील सरस्वती एक जटा देवी तुभ्यमेव समर्पयामि। बायां हाथ रोकि कऽ श्रीफलं नीराजलं सांग सायुध सवाहन सपरिवार अक्षोभ्य ऋषि सहित श्रीमद उग्रतारा नील सरस्वती एक जटा देवी अर्पणमस्तु। हाँ, यथा भाग नैवेद्यानि अक्षोभ्य ऋषि सहित श्रीमद उग्रतारा श्रीमन्नील सरस्वती श्रीमद एक जटा देवी अर्पणमस्तु। कनिए कनिए जल एक बेर आब लेल जेतै। लक्ष्मण्यं सांग सायुध सवाहन सपरिवार अक्षोभ्य ऋषि सहित श्रीमद उग्रतारा नील सरस्वती एक जटा देवी अर्पणमस्तु। चरण पर दए कऽ प्रणाम कयल। प्रणाम कए। द्वारां द्वादशां नित्यपुष्टां प्रदिशे विश्वं सर्वभूतानां तानि भूत। एहि भागसँ एक बेर ओम जानि कानि च पापानि ब्रह्महत्या समानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। ओम जानि कानि च पापानि ब्रह्महत्या समानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। ओम जानि कानि तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। ओम जानि कानि च पापानि ब्रह्महत्या समानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। ओम जानि कानि च पापानि ब्रह्महत्या समानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। जय।